Is by Dr. Janaki Sharan Acharya, and he'll be speaking on the topic of Swami Vidyaranya's philosophical reflections in Sarvadarshana Samgraha. It will be a Samskrita talk followed by a short English summary by Janaki Sharanji himself. Before we go forward, just a brief introduction. Dr. Janaki Sharan Acharya was born in Jodhpur, Rajasthan. He is a distinguished scholar in the field of Samskrita and Advaita Vedanta. He completed his BA honors in Sanskrit in 2007. His academic journey continued with achievements of a Shastri in Vedanta Darshana in 2010 and an Acharya in Advaita Vedanta in 2012 from Central Sanskrit University, Sringeri campus. His academic excellence was further recognized when he secured UGC, NET and JRF in 2011, followed by and also in 2013. He earned a PhD in Advaita Vedanta in 2016 with a thesis titled An Edition and Critical Study of Kaivalya Deepika with own Prabha commentary of Krishna from Sri Somnath Sanskrit University, Gujarat. And he has more than a decade of experience in teaching to undergraduate and postgraduate students. He has been a contributor to the field of Sanskrit studies. He has served as guest lecturer at Central Sanskrit University, Vedvyas campus. At present, he is working as assistant professor at Sri Somnath Sanskrit University. He is also he is the dean of faculty of Darshan in Sanskrit Somnath University at present. And he has authored and or edited 13 books and published 22 research papers in journals and 17 book chapters. He has also served as the editor of Som Jyoti and Shodh Jyoti. These are the journals in UGC care listed journals. Furthermore, Dr. Acharya has been actively involved in research projects guiding MPhil and PhD scholars and has delivered more than 80 lectures at conferences, seminars, and workshops. He has received several prestigious awards, including S.J. Jindal Trust Gold Medal, Lekhan Visharad, and Bharat Gaurava Pandit K.S. Ramaswamy Shastri National Award, among others. We are very fortunate to have you with us, Dr. Acharya. Please go ahead and start with your session. श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। अत्र अस्यां विद्यारण्य स्वामिनां यत् चरितं वर्तते तेषां व्यक्तित्वम् अथ च कृतित्वम् इति आन्तर्जालिके परिसंवादे अत्र उपस्थिताः सर्वेपि विद्वांसः प्रातः आरभ्य येषां विदुषाम् अत्र विद्यारण्यस्वामिनां विभिन्नपक्षान् समाश्रित्य येषां व्याख्यानानि जातानि तान् सर्वान् अपि विदुषः प्रणिपत्य अथ च विशेषतया अहम् आभारम् अभिव्यनज्मि श्री नितिन् श्रीधर महोदयं प्रति यतोहि तैः मम कृते विद्यारण्यस्वामिनां विषये एतस्मिन् परिसंवादे किञ्चित् वक्तुम् अवसरः प्रदत्तः। अतः अत्र ये श्रोतारः संयुक्ताः सन्ति तान् सर्वान् अपि श्रोत्रीन् अथ च विदुषः प्रणम्य विद्यारण्यस्वामिनां यः सर्वदर्शनसङ्ग्रह इत्याख्यः ग्रन्थः वर्तते तं ग्रन्थम् अधिकृत्य यथामति यथासमयम् अहम् ईषद् ब्रुवे। वस्तुतः विद्यारण्य स्वामिनां यत् जीवनम् अस्ति तद् जीवनं तु प्रायः सर्वैः दार्शनिकैः ज्ञायते एव यत् पूर्वाश्रमे माधवाचार्यरूपेण ते आसन् ततः परं चरमाश्रमे ते विद्यारण्यस्वामिरूपेण तत्र सन्यासं स्वीकृत्य शङ्कराचार्यपदमपि ते अधिष्ठितवन्तः अपि च
शृङ्गेरी पीठस्य तत्र ते शङ्कराचार्यपदेपि कार्यं कृतवन्तः। सर्वदर्शनसङ्ग्रहस्य ग्रन्थस्य विषये किञ्चित् यदि वक्तव्यं भवति तर्हि प्रथमं तु एतत् प्रायः सर्वेषामपि दार्शनिकानां दृष्ट्या अयं सर्वदर्शनसङ्ग्रहग्रन्थः अत्यन्तं महत्त्वपूर्णः वर्तते। अस्माकं दार्शनिकसमवाये यदि कश्चन जिज्ञासु कश्चन छात्रः यदि आगच्छति तर्हि चिन्तयन्तु सर्वादौ यदि सः कस्यचिदपि दर्शनस्य अथवा दर्शनशास्त्रे यदि प्रविवक्षुः अस्ति तर्हि कः ग्रन्थः स्यात् दर्शनशास्त्रे प्रवेशाय, तर्हि सर्वदर्शनसङ्ग्रह इति यः ग्रन्थः वर्तते माधवाचार्याणां, सः ग्रन्थः नितान्तम् उपादेयः वर्तते। एतस्य कारणानि बहुविधानि वर्तन्ते। बहुषु कारणेषु एकं तु एवमस्ति कि एतस्य ग्रन्थस्य तत्तत् दर्शनानां निरूपणस्य यः क्रमः वर्तते, दर्शनानां निरूपणस्य या प्रतिपादनशैली वर्तते, अपि च तत्तत् दर्शनानां यानि तत्त्वानि वर्तन्ते, तेषां तत्त्वनिरूपणे यथा माधवाचार्याणां ताटस्थ्यं वर्तते, है न? एतानि सर्वाणि अपि कारणानि एतस्य ग्रन्थस्य विद्वत्समाजे प्रतिष्ठापकानि सन्ति। अतः अयं यः सर्वदर्शनसङ्ग्रहग्रन्थः वर्तते, सः ग्रन्थः अत्यन्तं पाण्डित्यपूर्णः अयं ग्रन्थः वर्तते, अपि च विद्वत्समाजे अयं ग्रन्थः विजयते। विद्यारण्यस्वामिनां यदा वयं सर्वदर्शनसङ्ग्रहं यदा पश्यामः तर्हि पश्यन्तु नाम विशिष्य यदि छात्राणां कृते उच्यते तर्हि कस्यचिदपि ग्रन्थस्य लेखने के अवधेयाः अंशाः भवितुम् अर्हन्ति, ते सर्वेपि अवधेयाः अंशाः एतस्मिन् सर्वदर्शनसङ्ग्रहे वयं द्रष्टुं शक्नुमः। कथं पश्यन्तु, सर्वादौ तैः यथा दर्शनानां सर्वदर्शनसङ्ग्रहे 16 दर्शनानां तैः उल्लेखः कृतः अस्ति। तत्र चार्वाकदर्शनादारभ्य 16तमं दर्शनं यद् चरमं दर्शनम् अस्ति, नाम दर्शनशास्त्रस्य या परिणतिः वर्तते, कथम् आदौ स्थूल तत्त्वानां विषयाणां ज्ञानं सम्प्राप्य ततः परम् इतोपि अग्रे सूक्ष्मं इतोपि सूक्ष्मतरं सूक्ष्मतमं प्रति विषयं प्रति यदा गम्यते तदा अन्तिमं यत् दर्शनशिरोमणिरूपेण दर्शनमुकुटमणिरूपेण यद् दर्शनं विराजते अद्वैतदर्शनं तस्य अद्वैतदर्शनस्य सर्वदर्शनसङ्ग्रहे सर्वान्ते उल्लेखः वर्तते। यतोहि तादृशं यद् अद्वैतदर्शनम् अस्ति तस्य दर्शनस्य कृते या आधारभूमिः अपेक्षते, तस्य दर्शनस्य सिद्धान्तान् अवगन्तुं यादृशी भूमिका अपेक्षते, यादृशं सामर्थ्यम् अपेक्षते, यादृशं तत्त्वावबोधः अपेक्षते, तत्सर्वमपि ततः पूर्वतनदर्शनेषु सर्वदर्शनसङ्ग्रहकारेण माधवाचार्येण क्रमशः तत्सर्वम् अपि निरूपितमस्ति। अनन्तरं एषः यः क्रमः वर्तते सर्वदर्शनसङ्ग्रहे विद्यारण्यस्वामिनां इयं या दार्शनिकी दृष्टिः वर्तते कि कथं तस्मिन् तत्तद्दर्शने जिज्ञासूनां प्रवेशः भवति, अपि च कथं तत्रैव यथा आरम्भे चार्वाकदर्शनस्य उल्लेखः अस्ति, तर्हि चार्वाकदर्शनं ज्ञात्वा एव यः जिज्ञासु वर्तते सः जिज्ञासु तत्रैव शान्तः न भवति, इतोपि तस्य जिज्ञासा वर्धते, तर्हि अग्रिमस्य दर्शनस्य इत्युक्ते चार्वाकदर्शनं विज्ञाय तत्र यानि तत्त्वानि प्रतिपादितानि सन्ति, इतोपि यदा सः सम्यक् रूपेण विचारयति कश्चन जिज्ञासु, तर्हि इतोपि तस्य मनसि जिज्ञासा समुद्भवति, इतोपि एतस्य अग्रेपि किमपि स्यात्, अत्र यद् निरूपितमस्ति तदेव पूर्णं नास्ति, तर्हि तस्य मनसि ये प्रश्नाः उद्भूताः भवन्ति तेषां प्रश्नानां समाधानम् अग्रिमं यद् दर्शनम् अस्ति तद् दर्शनं करोति। अपि च अतः सर्वदर्शनसङ्ग्रहे विद्यारण्यस्वामिनाम् इयं या एका शोधदृष्टिः वर्तते कि दर्शनानां निरूपणे या क्रमबद्धता वर्तते सा क्रमबद्धता अत्यन्तं वैज्ञानिकी वर्तते, अपि च
अस्माकं बुद्धिः येन क्रमेण विषयाणां ग्रहणं कर्तुं समर्था भवति, तेनेव क्रमेण एतेषां दर्शनानां निरूपणं सर्वदर्शनसङ्ग्रहे कृतमस्ति। विद्यारण्यस्वामिनां नाम सर्वदर्शनसङ्ग्रहकारस्य अयं यः क्रमः वर्तते, सः क्रमः वस्तुतः श्रौतः क्रमः अपि वर्तते। श्रुतिषु अपि बहुत्र वयं पश्यामः यथा आदौ स्थूल अरुन्धति न्यायेन आदौ यः स्थूलः विषयः भवति तस्य स्थूलविषयस्य ज्ञानं श्रुतिः कारयति। ततः परं स्थूलविषयस्य ज्ञाने जाते सति क्रमशः श्रुतिः यः सूक्ष्मः विषयः भवति तं सूक्ष्मं विषयं प्रति अस्मान् नयति। यतोहि एतादृशं यद् दर्शनस्य चरमोत्कर्षरूपेण यः निकर्षः वर्तते, अद्वैतरूपः यः निकर्षः वर्तते, तत्तु अत्यन्तं सूक्ष्मं वर्तते। अतः तत्तु कठोपनिषद्रीत्या दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः। अतः एतादृशं यद् सूक्ष्मनिरूपणं माधवाचार्येण एतस्मिन् सर्वदर्शनसङ्ग्रहे दर्शनानां कृतमस्ति, तद् अत्यन्तं नाम उपादेयं वर्तते। अतः एव एषः यः ग्रन्थः वर्तते, एषः ग्रन्थः विद्वत्समाजे अत्यन्तं समादृतः वर्तते। द्वितीयं मया अत्र एतदेकं वक्तव्यमस्ति, विद्यारण्यस्वामिनां सर्वदर्शनसङ्ग्रहे तत्तद् दर्शनस्य निरूपणे यत् ताटस्थ्यं वर्तते, तत् ताटस्थ्यम् अत्यन्तं श्लाघ्यं वर्तते, अत्यन्तं श्लाघनीयं वर्तते, प्रशंसनीयं च वर्तते। पश्यन्तु, वयं पश्यामः कि नाम माधवाचार्यैः अयं यः सर्वदर्शनसङ्ग्रहः यः ग्रन्थः लिखितः, तत्र तेषां पाण्डित्यपूर्णशैली तु विद्यते एव। अपि च तत् पाण्डित्यपूर्णशैल्या तत्काले प्रसिद्धानां दर्शनानां सङ्कलनस्य यः प्रयासः तैः विहितः वर्तते, तेषां दर्शनानां सर्वाङ्गरूपेण विवेचना एतस्मिन् ग्रन्थे या कृता वर्तते, एतादृशः सङ्ग्रहः अन्यत्र दुर्लभः वर्तते। अपि च कदाचित् एतादृशः सङ्ग्रहः अत्यन्तं दुष्करः अपि वर्तते, न? यतोहि तत्तद् दर्शनस्य विवेचनायां यानि वाक्यानि यानि वाक्यानि उद्धृतानि वर्तन्ते, तादृशवाक्यानां या पुष्कलता वर्तते, सा पुष्कलता सर्वदर्शनसङ्ग्रहकारस्य यत् पाण्डित्यं वर्तते, तस्य पाण्डित्यस्य अत्यन्तं प्रकृष्टं स्वरूपं तत्र विद्योतितं भवति। प्रायः लोके इदमपि दृश्यते कि कस्यचित् विशिष्टसम्प्रदायस्य कश्चन लेखकः यदि इतरसम्प्रदायस्य तत्त्वानां विवेचनां करोति, ग्रन्थरूपेण लेखनं करोति, तर्हि तस्मिन् ताटस्थ्यं प्रायः न भवति। सः स्वसम्प्रदायगत स्व अभिरुचिगत विचाराणां तस्मिन् ग्रन्थे अवश्यम् आरोपणं करोति। कुत्रचित् तु शब्दशः आरोपणं करोति, कुत्रचित् शब्दशः आरोपणं न करोति चेत् अर्थतः क्वचित् तादृश स्वमनोगतविचाराणाम् आरोपणं तत्र भवति। न इत्युक्ते अन्यूनं सः तस्य विवेच्य सम्प्रदायस्य कुत्रचित् आलोचनमपि करोत्येव। यतोहि यः विवेचनीयः विषयः वर्तते, सः तस्य सम्प्रदायगतः विषयः नास्ति। अतः कस्यापि लेखकस्य कृते, ग्रन्थकारस्य कृते निष्पक्षभावेन नाम तेन भाव्यम्, अथवा यत् ऑब्जेक्टिविटी यद् उच्यते, वस्तुनिष्ठता या उच्यते, तस्याः आशा अत्यन्तं नाम दुराशा एव वर्तते साम्प्रतिके काले वा पूर्वकालेपि, नाम एतादृश दर्शनानां निरूपणे। किन्तु माधवाचार्याणां यदा वयं सर्वदर्शनसङ्ग्रहग्रन्थं पश्यामः, तद् अत्यन्तं नाम एषः यः वर्तते, नाम वर्णनीयः यः विषयः वर्तते कि ग्रन्थकारस्य यत् या निष्पक्षता वर्तते अथवा वस्तुनिष्ठता वर्तते, तस्य अपवादः वर्तते। माधवाचार्याः नाम एतस्य नियमस्य ते अपवादभूताः वर्तन्ते। कस्यापि सम्प्रदायस्य, कस्यापि दर्शनस्य विवेचनायां भवतु नाम तत् चार्वाकदर्शनं भवतु, आचार्याणां या निष्पक्षता वर्तते सा अत्यन्तं श्लाघनीया वर्तते।
अनन्तरं यदा सर्वदर्शनसङ्ग्रहे चार्वाकदर्शनं पठामः तदा तथैव ज्ञायते यत् नाम चार्वाकदर्शनस्य निरूपणम् अत्र कश्चन यः परमचार्वाकः वर्तते स एव कृतवान् अस्ति। अनन्तरं तथा रूपेण चार्वाकदर्शनस्य वा अन्यदर्शनस्य निरूपणं कृतम् अस्ति कि तस्य दर्शनस्य सर्वदर्शनसङ्ग्रहे अध्ययनकाले कदाचित् तदेव दर्शनं सर्वोत्कृष्टं वर्तते। तथा रूपेण तैः निरूपणं कृतम् अस्ति। अतः प्रत्येकमपि दर्शनस्य ये सिद्धान्ताः वर्तन्ते, ये पदार्थाः वर्तन्ते, तेषां व्याख्यायाम् इतोपि अधिका स्पष्टता भवेत्। तदर्थं तैः निर्विकारभावेन सर्वदर्शनसङ्ग्रहे तत्तद्दर्शनानां निरूपणं कृतमस्ति। एतदेव वस्तुतः कारणमस्ति अहं मन्ये कि भारतीयदर्शनानाम् अध्ययनकाले तेषां यः सर्वदर्शनसङ्ग्रहग्रन्थः वर्तते सः ग्रन्थः अत्यन्तं महत्त्वपूर्णः वर्तते। अपि च तत्तत् दर्शनस्य समग्रोऽपि यः विषयः वर्तते सः विषयः साकल्येन तैः निरूपितः वर्तते। एतदपि सर्वदर्शनसङ्ग्रहस्य एकं वैशिष्ट्यं वर्तते। अपि च वयं पश्यामः कि सर्वदर्शनसङ्ग्रहे तत्तत् दर्शनस्य निरूपणस्य या प्रतिपादनशैली वर्तते सा शैली अपि नितान्तम् उपादेया वर्तते। नाम कियत् पाण्डित्यम् आसीत् माधवाचार्याणाम् आचार्याणां कि प्रत्येकमपि दर्शनस्य यत् निरूपणं वर्तते तद् निरूपणं तैः तथा न केवलं ताटस्थ्यभावेन कृतमस्ति अपितु साकल्येन निरूपणं कृतमस्ति। नाम तस्य दर्शनस्य ये सिद्धान्ताः सन्ति तेषां सिद्धान्तानां यथायथं तैः निरूपणं कृतमस्ति। कदाचित् एतादृशं निरूपणं तत्तद् दर्शनस्य ये प्रकरणग्रन्थाः सन्ति तेषु ग्रन्थेषु अपि तथा स्पष्टतया साकल्येन तेषां विषयाणां निरूपणं नास्ति यथा निरूपणं सर्वदर्शनसङ्ग्रहे वयं पश्यामः। अतः एतेन नाम स्वामीनां नाम इत्युक्ते माधवाचार्याणां सर्वेषु तन्त्रेषु सर्वेषु शास्त्रेषु यत् पाण्डित्यमस्ति तदपि अत्यन्तं तलस्पर्शी यत् पाण्डित्यं वर्तते अगाध अप्रतिम यत् पाण्डित्यं वर्तते तत् पाण्डित्यम् अनेन विद्योतते। अपि च पश्यन्तु भवन्तः सर्वदर्शनसङ्ग्रहे विद्यारण्य नाम माधवाचार्याणां या प्रतिपादनशैली वर्तते दर्शनस्य निरूपणस्य या शैली वर्तते तत्र कतिपय यानि वैशिष्ट्यानि वर्तन्ते तानि अहम् अत्र वक्तुम् इच्छामि। एकं तु स्वाभिप्राये प्रकटनसामर्थ्यं माधवाचार्याणां सर्वदर्शनसङ्ग्रहे वयं प्रतिपङ्क्ति वयं द्रष्टुं शक्नुमः। यः विषयः तैः प्रतिपादनीयः वर्तते तस्य विषयस्य प्रतिपादनम् अल्पैः शब्दैः अल्पाक्षरैः यथा सूत्रं भवति तथा अल्पैः शब्दैः तस्य दर्शनस्य तत्तद् विषयस्य प्रतिपादनं कथंकारः करणीयः तत्सर्वमपि अत्र वयं द्रष्टुं शक्नुमः। अतः चार्वाकदर्शनं भवतु वा आर्हतदर्शनं भवतु वा रामानुजदर्शनं भवतु तत्र तत्तद्दर्शनस्य प्रतिपादन समये न तत्तद्दर्शनस्य यः अभिप्रायः वर्तते तस्य अभिप्रायस्य प्रकटनसामर्थ्यं अमीषाम् आचार्याणां नितान्तं श्लाघनीयं वर्तते। अपि च एतदपि अत्र अवधेयं भवति कि तत्तद्दर्शनस्य यदा ते आचार्याः प्रतिपादनं कुर्वन्ति तदा प्रायः तत्र तेषां या शैली वर्तते सा शैली यद्यपि अयं ग्रन्थः दर्शनस्य ग्रन्थः वर्तते सर्वदर्शनसङ्ग्रहः दर्शनस्य ग्रन्थः अस्ति तथापि तस्मिन् ग्रन्थे कतिपय विशिष्टशब्दानां प्रयोगः तैः कृतः यः प्रयोगः कृतः वर्तते सः प्रयोगः नाम अत्यन्तम् एतस्य ग्रन्थस्य यत् महत्त्वं वर्तते तद् वर्धते। कथं पश्यन्तु यथा वयं चार्वाकदर्शनस्य निरूपणं कृत्वा ततः परं अग्रे नाम एतत् बौद्धदर्शनस्य निरूपणम् आर्हतदर्शनस्य निरूपणं यथा अस्ति तर्हि कुत्रचित् बौद्धानां यथा निरूपणं क्रियते आदौ
तर्हि तेषां कृते मुक्तकच्छाः इति शब्दस्य प्रयोगः वर्तते। यद्यपि अयं शब्दः केवलं नाम एकस्य अर्थस्य वाचकः वर्तते, किन्तु एतस्य शब्दस्य पृष्ठे एका सुदीर्घा नाम तेषां या साम्प्रदायिकी या प्रवृत्तिः वर्तते, सा प्रवृत्तिः अत्र ध्वनिता भवति। एवमेव नाम कटाक्षरूपेण निरूपणं यत् क्रियते कि तेन यः विवक्षितार्थः वर्तते, सः विवक्षितार्थः अपि तत्र उक्तः भवति, अपि च शब्दमर्यादा अपि एतादृशग्रन्थानां यदा रचना भवति तदा तादृशशब्दानां या मर्यादा भवति, सा मर्यादा अपि अत्र सुरक्षिता अस्ति। अतः बौद्धानां कृते यथैव ग्रन्थस्य बौद्धदर्शनस्य आरम्भः भवति, तर्हि इदानीं मुक्तकच्छाः इति यथा शब्दस्य प्रयोगः वर्तते। बौद्धदर्शनस्य निरूपणानन्तरं यदा आर्हतदर्शनस्य निरूपणं क्रियते, तर्हि मुक्तकच्छानां मतम् असहमानाः एते विवसनाः, तर्हि एतादृशशब्दप्रयोगाः ये वर्तन्ते, तादृशशब्दप्रयोगः अपि एतस्य ग्रन्थस्य या शोभा वर्तते, तां शोभां वर्धयति। एतत्तु अस्ति एव, अपि च इतोपि एकं द्रष्टव्यं भवति अत्र। प्रायः सर्वत्र विषयाणां निरूपणे, सर्वदर्शनसङ्ग्रहे आचार्यैः न्यायानां तत्र प्रयोगाः भूरिशः कृता वर्तन्ते। अपि च तादृश यानि वाक्यानि सन्ति, यानि वाक्यानि अग्रे गत्वा कदाचित् कुत्रचित् सुभाषितरूपेण परिणतानि सन्ति, न हि मृगाः सन्ति इति स्थालयो नाधिश्रियन्ते वा। तर्हि एतादृशी या साहित्यिकशैली वर्तते, तया शैल्या अपि वस्तुतः दर्शनग्रन्थानाम् अध्ययनम् एतादृशसाहित्यिकशैल्या, रसप्रदशैल्या, रसानुभूत्या सह दर्शनग्रन्थस्य अध्ययनम् इत्युक्ते तत्तु वस्तुतः सर्वदर्शनसङ्ग्रहः एव वर्तते। अनन्तरं विद्यारण्यस्वामिनां यत् पाण्डित्यमस्ति, तद्विषये तु किं वक्तुं शक्यते। तैः नाम पूर्वाश्रमे बहूनां ग्रन्थानां रचना कृता वर्तते, धर्मशास्त्रसम्बद्धग्रन्थानां रचना कृता वर्तते, वेदान्तशास्त्रसम्बद्धग्रन्थानां रचना वर्तते, अन्य इतरपुराणादिविषयेपि तेषां ग्रन्थाः वर्तन्ते इति अस्माभिः इतिहासग्रन्थैः ज्ञायते। अतः सर्वत्र तत्तत् दर्शनस्य यत् वास्तविकं स्वरूपम् अस्ति। अनन्तरं वयं पश्यामः कि एतस्य ग्रन्थस्य रचना यस्मिन् काले जाता आसीत्, तस्मिन् काले कदाचित् इदानीं ये तत्तत् दर्शनस्य ग्रन्थाः अथवा प्रकरणग्रन्थाः अथवा केचन वादग्रन्थाः यथा समुपलब्धाः भवन्ति, ते ग्रन्थाः तत्काले नासन्। तथापि सर्वेषामपि दर्शनानां यानि तत्त्वानि वर्तन्ते, ये सिद्धान्ताः वर्तन्ते, तेषां सिद्धान्तानां तथाविधं सङ्कलनं विधाय तैः सर्वदर्शनसङ्ग्रहः प्रणीतः वर्तते। अतः सर्वदर्शनसङ्ग्रहे आचार्याणां या दार्शनिकी दृष्टिः वर्तते, सा दार्शनिकी दृष्टिः अत्यन्तं उत्कृष्टा, अपि च तत् निष्पक्षभावेन निर्विकारभावेन पूरिता आसीत्। ग्रन्थं दृष्ट्वैव वयं ज्ञातुं शक्नुमः यत् प्रायः तत्र यथा ग्रन्थानां नामानि उद्धृतानि वर्तन्ते, ग्रन्थकर्तॄणां नामानि उद्धृतानि वर्तन्ते, विभिन्न श्रुतिवाक्यानां, न केवल श्रुतिवाक्यानाम्, अपि तु तस्य दर्शनस्य यानि वाक्यानि सन्ति, तेषां वाक्यानामपि तैः यथा नाम शुद्धतया उद्धरणं दत्तमस्ति, तत् वस्तुतः सर्वमपि अत्यन्तं श्लाघनीयं वर्तते। कदाचित् तादृशाः केचन ग्रन्थाः सर्वदर्शनसङ्ग्रहे उल्लिखिताः सन्ति, तेषां केवलम् इदानीं वयं नाम एव प्राप्नुमः। सर्वदर्शनसङ्ग्रहात् केवलं नाम एव अस्माभिः ज्ञायते, किन्तु सः ग्रन्थः कुत्र अस्ति इदानीम् अस्माभिः तादृशाः ग्रन्थाः केचन न प्राप्यन्ते, किन्तु तैः एतादृशग्रन्थानामपि सङ्कलनं सर्वदर्शनसङ्ग्रहे कृतमस्ति। अपि च कतिपय अज्ञातग्रन्थकर्तॄणामपि नामानि सर्वदर्शनसङ्ग्रहे वयं द्रष्टुं शक्नुमः।
अतः प्रायः शताधिक ग्रन्थानां ग्रन्थकाराणां नामानि अथवा वाक्यानाम् उद्धरणानि वयम् एतस्मिन् ग्रन्थे द्रष्टुं शक्नुमः। अहम् एकः यः विषयः वर्तते कि कथम् एतेषां सर्वदर्शनविद्यारण्यस्वामिनां न पूर्वाश्रमे रचितस्य सर्वदर्शनसङ्ग्रहस्य या प्रतिपादनशैली वर्तते, या विद्यारण्यस्वामिनां दार्शनिकी दृष्टिः वर्तते, सा दृष्टिः अथवा प्रतिपादनपद्धतिः, प्रतिपादनवैशिष्ट्यं कथं सर्वातिशयतया शोभते, तद्विषये 5 निमेषेषु एकम् उद्धरणं दत्त्वा अहं मदीयं यत् वाग्व्यापारमस्ति तस्य उपसंहारं करिष्यामि। चिन्तयन्तु यदा नाम अद्वैतपक्षः वर्तते कि ब्रह्मेव यद् ब्रह्म यद् अस्ति तद् ज्ञानस्वरूपम् अस्ति, जीवः अविद्यानिमित्तकः वर्तते। अनन्तरं अविद्यानिमित्तकः जीवः एव यदा तत्त्वज्ञानं प्राप्नोति, तत्त्वज्ञानेन च जीवः ब्रह्मरूपं भवति। अतः अयं यः प्रपञ्चः वर्तते, सः प्रपञ्चः तस्मिन् ब्रह्मणि विवर्तरूपः वर्तते। तस्य प्रतीयमानत्वम् एतस्य प्रपञ्चस्य प्रतीयमानत्वमेव वर्तते, कल्पनामात्रत्वमेव वर्तते। अनन्तरम् एतद्विषये बहूनि श्रुतिवाक्यानि शास्त्रवचनानि अपि तत्र उद्धृतानि वर्तन्ते। एतस्य पक्षस्य यदा निरूपणं यथा रामानुजदर्शने अत्र वयं पश्यामः, तदा आचार्याः तत्र रामानुजाचार्याः तत्र रामानुजदर्शनस्य निरूपणप्रसङ्गे एतस्य पक्षस्य तत्र खण्डनं कुर्वन्ति। अनन्तरं ते एवं तत्र वदन्ति कि यत् अद्वैतपक्षे एकविज्ञानेन सर्वविज्ञानस्य या प्रतिज्ञा कृता वर्तते, अतः ब्रह्मैव एकमात्रं यद् वस्तु वर्तते, सत्यं वस्तु वर्तते, एतदतिरिक्तं सर्वं मिथ्या वर्तते, सर्वोऽपि संसारः ततः विवृतभूतः अस्ति, अतः संसारः मिथ्या वर्तते इति। इदानीं यदा एतस्य निरूपणं यदा रामानुजदर्शने यदा सर्वदर्शनसङ्ग्रहकारेण क्रियते, तदा पश्यन्तु तेषां कथं युक्तयः वर्तन्ते अत्र। कदाचित् सर्वदर्शनसङ्ग्रहे याः युक्तयः तस्य दर्शनस्य निरूपणे प्रयुक्ताः वर्तन्ते, ताः युक्तिः समाश्रित्य तत्तत् दर्शनकारैः स्वस्व दर्शनेषु अनन्तरं ये ग्रन्थाः रचिताः सन्ति, तेषु ग्रन्थेषु विद्यारण्यस्वामिभिः एतस्मिन् ग्रन्थे याः युक्तयः प्रदर्शिताः आसन् सर्वदर्शनसङ्ग्रहे, तासां युक्तीनां प्रयोगः तैः कृतः वर्तते। पश्यन्तु, सर्वदर्शनसङ्ग्रहे तत् एकविज्ञानेन सर्वं विज्ञातं भवति इति या प्रतिज्ञा वर्तते, तत्र सर्वदर्शनसङ्ग्रहकाराः एवं वदन्ति कि यदि अद्वैतमते ब्रह्मेव नित्यं वस्तु वर्तते, तद्भिन्नमखिलम् अनित्यं वर्तते, मिथ्या वर्तते इति मतं स्वीक्रियते, तर्हि एकविज्ञानेन सर्वविज्ञानस्य या प्रतिज्ञा वर्तते, सा प्रतिज्ञा व्यर्था भवति। यतोहि एकमात्रम् अद्वितीयं ब्रह्मेव सत्यम् अस्ति, तद्भिन्नम् इदं जगत् नास्ति एव। जगत् नास्ति तर्हि एकविज्ञानेन सर्वविज्ञानं सर्वपदेन तु जगदपि आगच्छति, अतः सर्वविज्ञानं कथं भवितुम् अर्हति? नाम इयं या प्रतिज्ञा वर्तते, सा प्रतिज्ञा व्यर्था भविष्यति। अतः अयं यः अंशः वर्तते, इमम् एव अंशम् आदाय अनन्तरकालिकाः ये ग्रन्थाः सन्ति, रामानुजदर्शनस्य ये ग्रन्थाः सन्ति, तेषु ग्रन्थेषु इयं या युक्तिः सर्वदर्शनसङ्ग्रहे उक्ता अस्ति, तां युक्तिमाश्रित्य तैः पुनः स्वस्य दर्शनस्य यः पक्षः वर्तते, सः पक्षः दृढीकृतः वर्तते। अनन्तरम् एतदुपरि पुनः भूयान् विचारः अपि तैः कृतः अस्ति। अतः एतादृशनिरूपणस्य यद् सामर्थ्यं वर्तते, तत् सामर्थ्यं केवलं वयमत्र सर्वदर्शनसङ्ग्रहे विद्यारण्यस्वामिप्रणीते सर्वदर्शनसङ्ग्रहे वयमत्र द्रष्टुं शक्नुमः। अतः एतादृशः अयं यः ग्रन्थः वर्तते, सः ग्रन्थः वस्तुतः अद्वितीयः वर्तते। अद्वितीया च विद्यारण्यस्वामिनां दार्शनिकी दृष्टिः अत्र सर्वदर्शनसङ्ग्रहे दृश्यते।
तां काश्मीरादारभ्य सुदूरदक्षिणं प्रति नाम विभिन्न प्रदेशेषु कालभेदेन प्रान्तभेदेन नाम स्थानभेदेन अपि बहुत्र दर्शनस्य भेदाः दृश्यन्ते। अतः सर्वेषामपि सर्वेषामपि दर्शनानां सङ्कलनं विधाय अत्र सर्वदर्शनसङ्ग्रहे सर्वाणि अपि दर्शनानि मालारूपेण अत्र गुम्फितानि वर्तन्ते। अत एव अयं यः सर्वदर्शनसङ्ग्रहः ग्रन्थः वर्तते, सः ग्रन्थः विद्वत्समाजे नितान्तं समादृतः वर्तते। अपि च न केवलं विद्वत्समाजे, अपि तु ये दर्शनशास्त्रे ये प्रविविक्षवः सन्ति, जिज्ञासवः सन्ति, तेषां जिज्ञासूनां कृतेपि अयं ग्रन्थः नितान्तं उपादेयः वर्तते। न केवलं नाम आरम्भिकः ग्रन्थः एतेषां वर्तते, अपि तु चार्वाकदर्शनादारभ्य अन्ते सर्वोत्कृष्टदर्शनमुकुटमणिरूपेण निरूपितं यत् अद्वैतदर्शनमस्ति, तस्य अद्वैतस्य नाम तादृश अद्वैतभावं प्रति नेतुम्, अद्वैतभावस्य अनुभूतिं प्रति नेतुम् अयं ग्रन्थः एकः सोपानरूपेण अस्माकं सविधे अत्र विराजते। माधवाचार्यप्रणीतः अयं सर्वदर्शनसङ्ग्रहग्रन्थः। अतः एतस्य ग्रन्थस्य विषये ग्रन्थस्य प्रतिपादनशैली वर्तते, तत्र आचार्याणां या प्रतिपादनशैली वर्तते, विशिष्टशब्दानां प्रयोगः यः कृतः वर्तते, साहित्यिकशैली या वर्तते, अपि च तत्तत् दर्शनस्य निरूपणस्य या शैली वर्तते, एतत् सर्वमपि किञ्चित् अत्र यथाकालम् अहम् अत्र भवतां पुरतः अत्र उक्तवान्। अतः कदाचित् अत्र मया ये विषयाः उक्ताः सन्ति, अत्र ये विद्वांसः उपस्थिताः सन्ति, तेषां कृते तु एते सर्वेपि विषयाः सामान्याः एव सन्ति। तथापि एतस्य ग्रन्थस्य विषये मम मनसि ये भावाः आसन्, अपि च आचार्याणां विद्यारण्यस्वामिनां नाम तत्तत् दर्शनस्य निरूपणे या तेषां दार्शनिकी दृष्टिः वर्तते, प्रतिपादनशैली वर्तते, तद्विषये अहम् अत्र यथामति यथाकालं किञ्चिदत्र प्रस्तुतवान्। मम कृते अयं यः अवसरः प्रदत्तः अस्ति नितिन् महोदयेन, तान् प्रति अहं कार्तज्ञं विनिवेदयामि। तथैव अत्र अस्माकं आचार्यः नागराज पतुरी महाभागः अत्र विराजमानः सन्ति। तान् प्रति अपि अहं कार्तज्ञं विनिवेदयामि, मदीयान् प्रणामान् विनिवेदयामि। तैः एतावता तैः सह प्रत्यक्षं मेलनं न जातं, किन्तु भारतीयविद्वत्परिषदि प्रायः तैः सह कतिपयवारम् अस्माभिः नाम शब्दशः साक्षात्कारः तेषां जातः। अतः सर्वानपि उपस्थितान् विदुषः प्रणम्य अहम् अत्रैव विरमामि। नितिन् महोदयेन मम कृते एतस्य व्याख्यानस्य 5 निमेषात्मकं तत् अहं भवतां मुखात् एव श्रोतुकामः अस्मि। वस्तुतः अहं मध्ये किञ्चित् कार्यान्तरम् आगतं विश्वविद्यालयात्, अतः अद्य बहिः अस्मि, अतः तत् कर्तुं न शक्तवान् वस्तुतः। अतः अहं तत्र भवतः एव निवेदयामि, भवन्तः अस्माकं कृते इतोपि वस्तुतः न केवलं एतस्य सारांशम्, अपि तु सर्वदर्शनसङ्ग्रहे विद्यारण्यस्वामिनां या दार्शनिकी दृष्टिः वर्तते, तद्विषयेपि भवन्तः अस्माकं मार्गदर्शनं कुर्वन्तु इत्येव विनिवेद्य पुनरेकवारं सर्वान् प्रणम्य विरमामि। श्रीगुरुभ्यो नमः। नमो नमः। एतत् सम्यक् प्रतिपादनम् अनुवादं कर्तुं मम भाग्यं। Now let me just give a summary of this wonderful, very excellent presentation by Dr. Janaki Sharanacharya. True to his university teaching experience, in such a systematic way he presented the quality of presentation in Sarvadarshana Sangraha. His first point was that the sequence of a presentation of darshanas is in exactly the same sequence of the reader's thinking. The way exactly reader expects and reader's thought process goes, he follows that and he leads it, he guides the reader
exactly in the way the reader thinks, and he takes him from one darshana to the other, and he builds idea after the idea in such a way that the reader is educated from his known to the unknown in a very systematic way. And he mentions that the presentation style is also very scientific. It is scientific because it actually builds on the differences and similarities between various darshanas in such a systematic and meticulous and minute observations in the details. And the third point on which Dr. Janaki Sharan Acharya was dwelling for so much time is the neutrality and objectivity and impartiality in the presentation. And he goes on repeatedly, he comes to the Charvaka presentation. In fact, but for Sarvadarshana Sangraha, Charvaka Darshana would not have been known in India actually. Today, people talk so much about Charvaka and they take pride in being Charvakas. They say that they are actually followers of Charvaka, but all these so-called followers of Charvaka should be grateful to Vidyaranya Muni because it is he who brought it out. And that is why Dr. Chanakya Sharan Acharya repeatedly goes to how beautifully he presents Charvaka Darshana. And at a point, Dr. Janaki Sharan Acharya says that even if a Charvaka scholar would read that section, he would say exactly this is the way I would have presented it. He is so empathetic. Vidyaranya Muni is so empathetic to the darshana that he presents, and he presents it as if the scholar in that, the follower of the darshana is presenting it, and he gives a feeling that that is the best of the darshanas. Every time he presents that darshana, he talks as though he is presenting it to be the best of the darshanas. That is the level of empathy to which Vidyaranya Muni goes towards that darshana. And in that, Dr. Janaki Sharan Acharya gives the examples of even, for example, if it is Dvaita or Vishishtadvaita or other schools of Vedanta that he is presenting, if that school of Vedanta person comes and watches what he is doing, he would not disagree. He presents it exactly the way that Darshana would have presented. And he presents it such a neutral way, such an objective way, that even a scholar of that school of Vedanta would actually quote Sarvadarshana Sangraha for a brief presentation of that particular school. And he then moves on to the point of style of presentation. And in the style of presentation also, the scholarly style and the brevity, the simple sentences, the explanatory style and educating style in which he presents it are all amalgamated in such a beautiful way that the balance between scholarliness and simplicity of presentation are interwoven in the style of presentation. And he expresses his amazement at the level of meticulousness in the terminology of that Shastra also. Whenever, for example, Buddhism is presented or Arhata school is presented, that is Jain, what we call today Jain school, is presented, he uses exactly the terms that they would have presented, the terms that they would have used. And at a later point, he says, even not only the terminology, even the yuktis, the reasoning techniques used by the particular school are used exactly the way they would have presented it. So the level of objectivity to which he goes in presenting actually goes to the extent that he does justice to the school in such a way that the reader would know the terminology from the school itself. And then Dr. Janaki Sharan Acharya moves to the compilation that is available in the book. He says the quotations and references and citations that are given in the book are in such a useful way for us in research today that there are many books from which he quotes are today unknown. Those books are not available today.
those books are also quoted in the in Sarvadarshana Sangraha. So Sarvadarshana Sangraha would be the only source from where you would know those books. Such books are also quoted, and sentences from such sources are also quoted in the book. And finally, Dr. Janaki Sharanacharya goes to the point of giving some examples of how Vidyaranya presents each school. And he goes to the point of Advaita Vedanta, how he presents it, how the Brahman and Jagat issue is presented in the argument, how the arguments about Jagat not being different from Brahman are presented there. For all that, what kind of yuktis are to be presented. So in such a, and with those examples, how he presents Advaita Vedanta in such a systematic way, there also Dr. Janaki Sharanacharya ji shows that he presents it as though some neutral objective person is presenting Advaita Vedanta. He does not present it as if he has got an attachment for his own school of Vedanta also. He presents it in such a beautiful way, is what he so. And towards the end, he says that starting from Charvaka towards the end with Advaita Vedanta, he builds the idea in a step-by-step way, in a staircase style, and establishes the highest nature of Advaita Vedanta from his presentation of Advaita Vedanta. So repeatedly Dr. Janaki Sharanacharya keeps saying that probably this is the reason, probably the style, the method, the methodology, the writing style, everything that is there in this book, probably that is the reason even today this book has been the only recourse for all the contemporary scholars also repeatedly to go back again and again to this book for references towards any Indian school of philosophy, whether it is Vaidika or Avaidika, Astika, Nastika, heterodox or orthodox. So, by doing such a wonderful presentation, Dr. Janaki Sharanacharya ji has brought out, I think he left no aspect of the beauty of the book untouched today through his presentation. Wonderful, very excellent presentation, Dr. Janaki Sharanacharya ji. Thank you very much for that. Thank you very much. Thank you very much, Dr. Nagaraj, for an excellent summary. And thank you very much, Dr. Janaki Sharanacharya ji, for a very, very insightful presentation. Thank you both.